भाग एव भगवान् अस्तु दे वास्तेन वयं भगवन्तः स्याम तन्त्वा भगवद्भ इज्जो हवीति सनो भगपुर एता भवेह। અને માના ચરણોમાં તમારું તમામ વિચારો જે છે એમના ચરણોમાં અર્પણ કરવાના છે। सप्त स्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम् सप्तार्णवा सप्तकुलाचलाश्च सुनिष्ठुरं स्वाहा वन्देय उवाच स्वाहा ततस्तो सहितो विप्रातं मुनि समुपस्थितौ स्वाहा समाधिनां विष्णुतो सतवार्तिव सप्तमाङ्कवातो द्वैधान्यायवतानित संविदं स्वाहा विष्णु कथाकाशे चक्रुप्रवेशपार्थिवौ स्वाहा। चलो यजमानो यज्ञशाळानी अंदर आपનું સ્થાન ગ્રહણ કરી લ્યો। મને લાગે છે 5 ની બદલે 7 મિનિટ થઈ ગયું। चलो यजमानो તમારા સ્વસ્થાને વિરાજો। चामुंडाय विच्च स्वाहा ओम ह्रीं क्लीं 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 चामुंडाय विच्च स्वाहा। ओम चेदसि तद्गते क्षणमपि ध्यायन्ति कृत्वा स्थिरां तेषां वेश्मसु विभ्रमादरः स्वारी भवन्त्यश्चिरं माद्यल कुंजल कर्णताल तरला स्थैर्यं भजन्ते श्रियः। आर्भट्या सति खण्डमण्डित जटा जूटां ब्रुमण्डस्रजं
बन्धूकप्रसवारुणां वरधरां प्रेतासनाद्यासिनीं त्वां ध्यायन्ति चतुर्भुजां त्रिनयनामापीनतुङ्गस्तनिं मध्ये निम्नबलित्रयाङ्किततनू त्वद्रूपसंवित्तये जातेत्यल्पपरिच्छदे त्रिभुजां सामान्यमात्रे कुले निःशेषावचक्रवर्तिमलये लब्ध्वा प्रतापोन्नतः यद्विद्याधरवन्दवन्दितपदः श्रीवत्सराजो भवत् देवी त्वच्चरणाम्बुजप्रणतिजः सोऽयं प्रसादोदयः चण्डे त्वच्चरणाम्बुजार्चनविदे तृतीय कण्कणकोटिविपरिचयं ये सान्यजगमुकरा ते दण्डाकुशचक्रचापकुलिस श्रीवत्समस्याङ्किते जायन्ते पृथ्वी भुजर्कदमिवां भोजप्रभै पाणिभिः प्रहाक्षोणिभुजो विसस्तदितरे श्रीराज्यमद्वासवै स्त्वां देवी त्रिपुरे परां परकलां सन्त्यर्पपूजाविधौ यां यां प्रार्थयते मनस्थिरधियां तेषां त एव ध्रुवम् तां तां सिद्धिमाप्नुवन्ति तरसा विघ्नैरविघ्नीकृतः सुदानं जननि त्वमत्र भुवने प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं वक्तावासं स्मरे नित्यम् आयुर्भावसिद्धये प्रथमो वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च पुरवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यमठेन्द्र न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थे लभते विद्या धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादः गजवदना गणनाथ गजवदना गणनाथ नाथ गजवदना गणनाथ नाथ गजवदना गणनाथ गौरीवरतनया गुणेशा गौरीवरतनया गुणेशा गौरीवरतनया गुणेशा गौरीवरतनया गुणेशा गजवदना गणनाथ नाथ गजवदना गणनाथ गौरवः स्वः श्रीमन्महागणाधिपतये नमः अभिषेकस्नानं समर्पयामि पार्वती पतये